श्रीहनुमत्कवचम्। अस्य श्रीहनुमत्कवचस्तोत्रं महामन्त्रस्य वसिष्ठऋषिः, अनुष्टुप्छन्दः, श्रीहनुमान् देवता, मारुतात्मज इति बीजम्, अञ्जनासुनुरिति शक्तिः, वायुपुत्र इति किलकं, हनुमत्प्रसादसिद्ध्यर्थे जपे विनियोगः। उल्लङ्घसिन्धुसलिलं सलीलं यः शोकवह्नि जनकात्मजायः, आदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादो वायुसुतः पातु रामदूतस्थदङ्गुलिः, गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लघं, जानुनी मारुतिः पातु उरु पात्वसुरान्तकः, गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः, आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः, उदरं पातु भग्देहि हृदयं च महाबलः, वक्षो वालायुधः पातु अस्तनो चामितविक्रमः, पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत, करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः, पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतां वरः, कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः, वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः, ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा, कामरूपः कपोले मे फालं वज्रनखोऽवतु, शिरो मे पातु सततं जानकी शोकनाशनः, श्रीरामभक्तप्रवरः पातु सर्वकलेवरं, मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः, विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा, ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं, यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः, दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति, पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः, स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जने वृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीय महानुप्रभावः। इति श्री हनुमत्कवचम्। श्री आञ्जनेयभुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्दितशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं, भजे पावनं भावनानित्यवासं, भजे बालभानुप्रभाचारुभासं, भजे चन्द्रिकाकुन्दमन्दारहासं, भजे सन्ततं रामभूपालदासं, भजे लक्ष्मणप्राणरक्षातिदक्षं, भजे तोषितानेकगिर्वाणपक्षं, भजे घोरसङ्ग्रामसीमाहताक्षं, भजे रामनामातिसम्प्राप्तरक्षं। कृताभिलनाद क्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जय श्रीसमेतं भजे रामदूतं। चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां गणानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे। घनाद्रान्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणछोडिदक्षं भजे पिङ्गलाक्षं। महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामार्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजं प्रयातं प्रभाते प्रदोषे पिवाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति। उल्लङ्घसिन्धुसलिलं सलीलं यः शोकवह्नि जनकात्मजायः आदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादो वायुसुतः पातु रामदूतस्थदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लघं। जानुनी मारुतिः पातु उरु पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः। वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु। बाहुसुग्रीवमन्त्रकृत। करावक्षजयी पातु हनुमांश्च तदङ्गुलिः। पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः। वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा। कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः। श्रीरामभक्तप्रवरः पातु सर्वकलेवरं। मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः। विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं। यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः। दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति। पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जने वृतम्। अपि निजजनरक्षणैकदीक्षो वसगदतीय महानुप्रभावः। इति श्री हनुमत्कवचम्। श्री आञ्जनेय भुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्दितशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं। भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं। भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं। भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगिर्वाणपक्षं। भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं। कृताभिलनाथ क्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जय श्रीसमेतं भजे रामदूतं। चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां गणानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे। घनाद्रान्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणछोडिदक्षं भजे पिङ्गलाक्षं। महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य। कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामार्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजं प्रयातं प्रभाते प्रदोषे पिवाचार्धरात्रे पिमर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति। उल्लङ्घसिन्धुसलिलं सलीलं यः शोकवह्नि जनकात्मजायः आदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादो वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लघं। जानुनी मारुतिः पातु उरु पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः। वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत। करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं। मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः। दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जने वृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीय महानुप्रभावः। इति श्री हनुमत्कवचम्। श्री आञ्जनेय भुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्धितशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं। भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं। भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं। कृताभिलनाथक्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं। वियद्वाप्तकेशं भुजाश्लेषितास्मं जय श्रीसमेतं भजे रामदूतं। चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं। महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे। खगानां गणानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे। घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं। पदाघातभीताब्धिभूतादिवासं रणछोडिदक्षं भजे पिङ्गलाक्षं। महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां। हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी। भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य। कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं। नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामार्त्यकार्याय तुभ्यं। नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं। नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजं प्रयातं प्रभाते प्रदोषे पिवाचार्धरात्रेऽपि मर्त्यः। पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति। उल्लङ्घसिन्धुसलिलं सलीलं यः शोकवह्नि जनकात्मजायः। आदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं। श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। पादो वायुसुतः पातु रामदूतस्तदङ्गुलिः। गुल्फो हरीश्वरः पातु। जङ्घे चारणवल्लघं। जानुनी मारुतिः पातु उरु पात्वसुरान्तकः। गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः। उदरं पातु भग्देहि हृदयं च महाबलः। वक्षो वालायुधः पातु अस्तनो चामितविक्रमः। पार्श्वो जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत। करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः। पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः। वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा। कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः। श्रीरामभक्तप्रवरः पातु सर्वकलेवरं। मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः। विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं। यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः। दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति। पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जनेवृतम्। अपि निजजनरक्षणैकदीक्षो वसगदतीय महानुप्रभावः। इति श्री हनुमत्कवचम्। श्री आञ्जनेय भुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्धितशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं। भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं। भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं। भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगिर्वाणपक्षं। भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं। कृताभिलनाद क्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं। वियद्वाप्तकेशं भुजाश्लेषितास्मं जय श्रीसमेतं भजे रामदूतं। चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं। महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे। खगानां गणानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे। घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं। पदाघातभीताब्धिभूतादिवासं रणछोडिदक्षं भजे पिङ्गलाक्षं। महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां। हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। जराभारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामार्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजं प्रयातं प्रभाते प्रदोषे पिवाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति। उल्लङ्घसिन्धुसलिलं सलीलं यः शोकवह्नि जनकात्मजायः आदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादो वायुसुतः पातु रामदूतस्थदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लघं। जानुनी मारुतिः पातु उरु पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः। वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत। करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं। मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः। दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जने वृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीय महानुप्रभावः। इति श्री हनुमत्कवचम्। श्री आञ्जनेय भुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्दीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं। कृताभिलनाद क्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जय श्रीसमेतं भजे रामदूतं। चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां गणानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे। घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणछोडिदक्षं भजे पिङ्गलाक्षं। महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामार्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजं प्रयातं प्रभाते प्रदोषे पिवाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति। उल्लङ्घसिन्धुसलिलं सलीलं यः शोकवह्नि जनकात्मजायः आदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्कासम् उदारभुजविक्रमं। कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादो वायुसुतः पातु रामदूतस्थदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लघं। जानुनी मारुतिः पातु उरु पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः। वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत। करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं। मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः। दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जनेवृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीय महानुप्रभावः। इति श्री हनुमत्कवचम्। श्री आञ्जनेय भुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्दितशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगिर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं। कृताभिलनाथ क्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जय श्रीसमेतं भजे रामदूतं। चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां गणानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे। घनाद्रन्तजम्भारिदम्भोलिभारं। घनदृन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणछोडिदक्षं भजे पिङ्गलाक्षं। महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामार्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजं प्रयातं प्रभाते प्रदोषे पिवाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति। उल्लङ्घसिन्धुसलिलं सलीलं यः शोकवह्नि जनकात्मजायः आदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादो वायुसुतः पातु रामदूतस्थदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लघं। जानुनी मारुतिः पातु उरु पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः। वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत। करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं। मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः। दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति। पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जने वृतम्। अपि निजजनरक्षणैकदीक्षो वसगदतीय महानुप्रभावः। इति श्री हनुमत्कवचम्। श्री आञ्जनेय भुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्दीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगिर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं। कृताभिलनाथ क्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जय श्रीसमेतं भजे रामदूतं। चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां गणानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे। घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणछोडिदक्षं भजे पिङ्गलाक्षं। महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामार्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजं प्रयातं प्रभाते प्रदोषे पिवाचार्धरात्रे पिमर्त्यः। पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा राम भक्तिं प्रयाति। इति श्रीमदाञ्जनेय भुजङ्गप्रयाति स्तोत्रम्।